नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्त्यै। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयादितरदचार्थेषु विघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यद विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्म प्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुगमुगादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुखरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेति तन्मयतया तरवोभिरेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपम् अदितितीर्षदां समोदं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमयामि गुरुं मुनीनां। मूगं करोति वाचालं पङ्कुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्त्वन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमो विनशितैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्ययिमा पुरो विभुः निर्मायस्यते यदमूषु पुरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् भजांसि मे। जन्माद्यस्य यदो सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अध एकादशोऽध्यायः। मैत्रेय उवाच चरमस्वद्विशेषाणाम् एको संयुधः सदा परमाणुः स विज्ञेयो नृणामैक्यभ्रमो यतः सद एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परमहान विशेषो निरन्तरः एवं कालोऽप्यनुमित सौक्ष्म्ये स्थौल्ये च सत्तम संस्थानभुक्त्या भगवान् अव्यक्तो व्यक्तभृग्विभुः सकाल परमाणुर्वै यो भुङ्क्ते परमाणुतां सदो विशेषु भुग्यस्तु सकाल परमो महान् अणुर्द्वौ परमाणु स्यात् त्रसे रेणुस्त्रयस्मृतः जालार्करश्म्यवगतः खमेवानुपदन्नगात् त्रसरेणुत्रिगं भुङ्क्ते यकालः सत्रिडी स्मृतः शतभागस्तु वेदस्यै तैस्त्रिभिस्तु लवस्मृतः निमेषस्त्रिलभजो ज्ञेय आत्मा तस्ते त्रयक्षणः क्षणान् पञ्चविदुः काष्ठां लघुता दश पञ्च च लघूनी वै समान्नाता दश पञ्चनाडिका ते द्वे मुहूर्तप्रहरः षड्यामः सप्तमानृणां द्वादशार्धफलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैकृतच्छिद्रं यावत् प्रस्थजलप्लुतं यामश्चत्वार चत्वारो मर्त्यानामहनि उभे पक्ष पञ्चदशाहानि शुक्लकृष्णश्च मानद तयो समुच्चयो मासक पितॄणां तदहर्निशं द्वैतावृतुः षडयनं दक्षिणं चोत्तरं दिवि
अयने चाहनी प्राहुर्वत्सरो 12 स्मृतः संवत्सरशतं नृणां परमायुर्निरूपितम् ग्रहर्क्षताराचक्रस्थः परमाण्वादिना जगत् संवत्सरावसानेन पर्येत्य निमिषो विभुः संवत्सर परिवत्सर इडावत्सर एव च अनुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते ससृज्युशक्तिमुरुदोच्छ्वसयन् स्वशक्त्या पुंसो ब्रदामद्दिविदावदिभूतभेदः कालाख्यया गुणमयं क्रतुभिर्वितन्वं तस्मै बलिं हरद वत्सर पञ्चकाय विदुर उवाच पितृदेवमनुष्याणाम् आयुः परमिदं स्मृतं परेषां गतिमाचक्ष्व ये स्युः कल्पात् बहिर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराधेन चक्षुषां मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिश्चेदि च दुर्युगं दिव्यैर्द्वादशभिर्वेद शैसावधानं निरूपितं चत्वारि त्रीणि द्वे चैकं कृदादिषु यथा क्रमं सङ्ख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्याशयोरन्तरेण यः कालशतसङ्ख्ययोः तमेवाहुर्युगं तज्जाः यत्र धर्मो विधीयते धर्मच्च दुष्पान् मनुजान् कृते समनुवर्तते स एवेन्येष्वधर्मेण वेदिपादेन वर्धताम् त्रिलोक्यायुगसाहस्रं बहिरा ब्रह्मणो दिनं तावत्येव निशाताद यन्निमीलति विश्वसृक् निशावसान आरब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनून्भुञ्जंश्च दुर्दर्शः स्वं स्वं कालमनुर्भुङ्क्ते साधिगांह्येकसप्ततिं मन्वन्तरेषु मनवस्त ध्वंसो दृशयः सुराः भवन्ति चैव युगपल् सुरेशानुये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनकां तिर्यङ्नृपृतदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रस्तत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वम् अवत्युद्दित पौरुषः तमो मात्रापुपादाय प्रतिसंवृद्ध विक्रमः कालेनानुगदाशेष आस्ते तूष्णीं दिनात्यये तमेवान्वपिधीयन्ते लोका भूदादरस्त्रयः निशायामनुवृत्तायां निर्मुक्तः शशिभास्करं त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निना यन्द्यूष्मणामहर्लोका जनं भृग्वादयोधिदाः तावत् त्रिभुवनं सद्य कल्पान्दैदिकसिन्धवकां प्लावयन्त्युत्कटाडोप चण्डवातेरितोर्मयः अन्धः स तस्मिन् सलिल आस्ते नन्दासनो हरिः योगनिद्रानिमीलाक्षः स्तूयमानो जनालयैः एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अभक्षितं निवास्याभि परमायुर्वयशदं यदर्धमायुष्यस्तस्य परार्धमभिधीयते पूर्वपरार्थोपक्रान्तो ह्यपरोऽद्य प्रवर्तते पूर्वस्यादौ परार्थस्य ब्राह्मो नाम महानुभूत् कल्पो यत्राभवद्ब्रह्म शब्दब्रह्मेदियं विदुः तस्यैव चान्दे कल्पोऽभूत् अद्यं पात्मभविक्षक्षते यद्धरेर्नाभिसरस आसिल्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्याभिभारत वरावाराक इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्थाख्यो निमेष उपरच्यते अव्याकृतस्यानन्दस्य अनादेर्जगदात्मनः कालोऽयं परमाण्वादिर्द्विपरार्थान्त ईश्वरः नैवेशितुं प्रभुर्भुम्न ईश्वरो धाममानिनां विकारैः सहितो युक्तैः विशेषादिभिरावृतः आण्डकोशो बहिरयं पञ्चाशत्कोटिविस्तृतः दशोत्तराधिकैरत्य प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोडीशो ह्यन्तराशयः तदारुहरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकादशोऽध्यायः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय।